नमो नमः संस्कृत रसिकेभ्यः। श्रावयामि एकां कथां लक्ष्मी सरस्वतीयम्। एकस्मिन् रम्यप्रभाते स्वर्गे लक्ष्मीः विष्णुः सरस्वती च अमृतपानं कुर्वन्तः परस्परं वार्तालापं कुर्वन्ति स्म। तदा एव अकस्मात् लक्ष्मीः विष्णुम् अवदत्, हे विष्णु, वयं तु सदा सर्वदा तदेव नीरसं जीवनं जीवामः। तर्हि किमिच्छसि अधुना? इति विष्णुः अवदत्। अधुना अहं तु चायपानाय स्पृहयामि, नेच्छामि अमृतम्। तदर्थम् अहं पृथिव्याम् अटितुम् इच्छामि। अहं तु अधुना बहु व्यग्रः अस्मि। कियत्कालम्? न अधिकं, केवलं 3-4 वर्षाणि।